ओम श्री सांब शिवाय नमः। ओम श्री गणेशाय नमः। शिव महापुराणं प्रथमा विद्येश्वर संहिता अथ प्रथमोऽध्यायः। आद्यन्तमङ्गलमजात समानभावमार्यं तमीशं जरामरमात्मदेवं पञ्चाननं प्रबलपञ्चविनोदशीलं सम्भावये मनसि शङ्करं रम्बिकेशं। व्यासुवाच। धर्मक्षेत्रे महाक्षेत्रे गङ्गाकालिन्दीसङ्गमे प्रयागे परमे पुण्ये ब्रह्मलोकस्य वर्तमनि मुनयः संसितात्मानः सत्यव्रतपरायणाः महोजसो महाभागा महासत्रं वितेनिरे। तत्र सत्रं समाकर्ण्य व्यासशिष्यो महामुनि आजगाम मुनीन् द्रष्टुं सूतः पौराणिकोत्तमः। तं दृष्ट्वा सूतमायान्तं हर्षिता मुनयस्तदा चेतसा सुप्रसन्नेन पूजां चक्रुर्यथाविधि। ततो विनयसंयुक्ताः प्रोचुः साञ्जलयश्च ते सुप्रसन्ना महात्मानः स्तुतिं कृत्वा यथाविधि। रोमहर्षण सर्वज्ञ भवान् वैभाग्यगौरवात् पुराणविद्यामखिलां व्यासात् प्रत्यर्थमीयवान्। तस्मादाश्चर्यभूतानां कथानां तं हि वाचनं रत्नानामुरुसाराणां रत्नाकर इवार्णवः। यच्च भूतं च भव्यं च यच्चान्यद्वस्तु वर्तते न त्वया विदितं किञ्चित् त्रिषु लोकेषु विद्यते। तं मद्दिष्टवशादस्य दर्शनार्थमिहागतः कुर्वन् किमपि नः श्रेयो न वृथा गन्तुमर्हसि। तत्त्वं श्रुतं ईश्मनः सर्वं पूर्वमेव शुभाशुभं न तृप्तिमधिगच्छामः श्रवणेच्छा मुहुर्मुहुः। इदानीमेकमेवास्ति श्रोतव्यं सूतसन्मते तद्रहस्यमपि ब्रूहि यदि ते अनुग्रहो भवेत्। प्राप्ते कलयुगे घोरे नराः पुण्यविवर्जिताः दुराचाररताः सर्वे सत्यवार्तापराङ्मुखाः परापवादनिरताः परद्रव्याभिलाषिणः परस्त्रीसक्तमनसः परहिंसापरायणा देहात्मद्रष्टयो मूढा नास्तिकाः पशुबुद्धयः मातृपितृकृतद्वेषाः स्त्रीदेवाः कामकिङ्कराः विप्रालोभग्रहग्रस्ता वेदविक्रयजीवनः धनार्जनार्थमभ्यस्तविद्यामदविमोहिताः त्यक्तस्वजातिकर्माणः प्रायशः परवञ्चकाः त्रिकालसन्ध्यया हीना ब्रह्मबोधविवर्जिता अदयाः पण्डितं मन्या स्वाचारव्रतलोपकाः कृष्युद्यमरताः क्रूरस्वभावा मलिनाशयाः क्षत्रियाश्च तथा सर्वे स्वधर्मत्यागशीलिनः
असत्सङ्गाः पापरता व्यभिचारपरायणा अशूरा अरणप्रीताः पलायनपरायणाः कुचौरवृत्तयः शूद्रा कामकिङ्करचेतसः शस्त्रास्त्रविद्यया हीना धेनुविप्रवनोज्झिताः शरण्या वनहीनाश्च कामिन्युति मृगा सदा प्रजापालनसद्धर्मविहीना भोगतत्पराः प्रजासंहारका दुष्टा जीवहिंसा करामुद वैश्याः संस्कारहीनास्ते स्वधर्मत्यागशीलिनः कुपथाः स्वार्जनरतास्तुला कर्मकुवृत्तयः गुरुदेवद्विजातीनां भक्तिहीनाः कुबुद्धयः अभोजितद्विजाः प्रायः कृपणा बद्धमुष्टयः कामिनीजारभावेषु सुरता मलिनाशयाः लोभमोहविचेतस्काः पूतादिषु भ्रशोज्झिताः तदच्छूद्राश्च ये केचित् ब्राह्मणाचारतत्पराः उज्ज्वलाकृतयो मूढाः स्वधर्मत्यागशीलिनः कर्तारस्तपसां भूयो द्विजतेजोपहारकाः मृत्युकाराश्च मन्त्रोच्चारपरायणाः शालग्रामशिलादीनां पूजका होमतत्पराः प्रतिकूलविचाराश्च कुटिला द्विजदूषकाः धनवन्तः कुकर्माणो विद्यावन्तो विवादिनः आख्यानोपासनाधर्मवक्तारो धर्मलोपकाः शुभोपाकृतयो दम्भाः सुदातारो महामदाः विप्रादीन् सेवकान् मत्वा मन्यमाना निजं प्रभुं स्वधर्मरहिता मूढाः शङ्कराः बुद्धया महाभिमानिनो नित्यं चतुर्वर्णविलोपकाः सकुलीनान्निजान् मत्वा चतुर्वर्णैर्विवर्तना सर्ववर्णभ्रष्टकराः मूढा सत्कर्मकारिणः स्त्रियश्च प्रायशो भ्रष्टा भर्तृज्ञानकारिका श्वशुरद्रोहकारिण्यो निर्भया मलिनाशनाः कुहावभावनिरताः कुशीलाः स्मरविहलाः जारसङ्गरता नित्यं स्वस्वामी विमुखास्तथा तनया मात्रपित्रोश्च भक्तहीना दुराशयाः अविद्यापाठका नित्यं रोगग्रसितदेहकाः एतेषां नष्टबुद्धीनां स्वधर्मत्यागशीलिनां परलोके अपीह लोके कथं श्रुतगतिर्भवेत् इति चिन्ताकुलं चित्तं जायते सततं हि नः परोपकारसदृशो नास्ति धर्मोऽपरः खलु लघुपायेन येनैषां विभवेत् सद्यो अघनाशनं सर्वसिद्धान्तवित्तं हि कृपया तद्वदाधुना व्यासुवाच इत्याकर्ण्यं
कर इत्याकर्ण्यवचस्तेषां मुनीनां भावितात्मनां मनसा शङ्करं स्मृत्वा श्रुतः प्रोवाच तान् मुनीन्। इति श्रीमहापुराणे प्रथमायां विद्वेषसंहितायां मुनिप्रश्नवर्णनं नाम प्रथमोऽध्यायः। ॐ नमः शिवाय। अथ द्वितीयोऽध्यायः। सूत उवाच साधु पृष्टं साधवो वस्त्रैलोक्यहितकारकं गुरुं स्मृत्वा भवत् स्नेहाद्वक्षे तच्छृणुतादरात् वेदान्तसार सर्वस्वं पुराणं चैवमुत्तमं सर्वाघौघोद्धारकरं परत्र परमार्थदं कलिकल्मषविध्वंसि यस्मिन् शिवयशः परं विजृम्भते सदा विप्राश्चतुर्वर्गफलप्रदं तस्याध्ययनमात्रेण पुराणस्य द्विजोत्तमाः सर्वोत्तमस्य शैवस्य ये ते यास्यन्ति सद्गतिं तावद् विजृम्भते पापं ब्रह्महत्या पुरस्सरं यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् कलिमहोत्पाताः सञ्चरिष्यन्ति निर्भयाः यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि शास्त्राणि विवदन्ते परस्परं यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् स्वरूपं दुर्बोधं शिवस्य महतामपि यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत्यम्भटाः क्रूराः सञ्चरिष्यन्ति निर्भयाः यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वपुराणानि प्रगर्जन्ति महीतले यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि तीर्थानि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति जगत्यहो तावत् सर्वे मुदा मन्त्राः विवदन्ते महीतले यावच्छिवपुराणं हि नादेष्यति महीतले तावत् सर्वाणि क्षेत्राणि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वाणि पीठानि विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वाणि दानानि विवदन्ते महीतले यावच्छिवपुराणं हि नादेष्यति महीतले तावत् सर्वे च ते देवा विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले तावत् सर्वे च सिद्धान्ता विवदन्ते महीतले यावच्छिवपुराणं हि नोदेष्यति महीतले अस्य शैव पुराणस्य कीर्तनश्रवणात् द्विजाः फलं वक्तुं न शक्नोमि कार्ष्येन मुनिषत्तमाः तथापि तस्य माहात्म्यं वक्ष्ये किञ्चित्तु वो अनघाः चित्तमाधाय शृणोतु व्यासेनोक्तं पुरा मम एवच्छिवपुराणं हि श्लोकं श्लोकार्धमेव च यः पठेत् भक्तिसंयुक्तः सपापान् मुञ्चते क्षणात् एवच्छिवपुराणं हि यः प्रत्यहमतीन्द्रितः
यथाशक्ति पठेत् भक्त्या स जीवन्मुक्त उच्यते। एतच्शिवपुराणं हि यो भक्त्याच्यते सदा दिने दिने अश्वमेधस्य फलं प्राप्नोत्यसंशयम्। एवच्छिवपुराणं यः साधारणपदेच्छया अन्यतः शृणुयात्सोऽपि मत्तो मुच्यते पातकात्। एतच्छिवपुराणं यो नमस्कुर्यात् दूरतः सर्वदेवार्चनफलं स प्राप्नोति न संशयः। एवच्छिवपुराणं वै लिखित्वा पुस्तकं स्वयं यो दद्यात् शिवभक्तेभ्यस्तस्य पुण्यफलं शृणु। अधीतेषु च शास्त्रेषु वेदेषु व्याकृतेषु च यत्फलं दुर्लभं लोके तत्फलं तस्य सम्भवेत्। एतच्छिवपुराणं हि चतुर्दश्यामुपोषितः शिवभक्तसभायां यो व्याकरोति स उत्तमः। प्रत्यक्षरं तु गायत्री पुरश्चर्याफलं लभेत्। इह भुक्ताखिलानि कामानन्ते निर्वाणतां व्रजेत्। उपोषितश्चतुर्दश्यां रात्रौ जागरणन्विता यः पठेत् शृणुयादापि तस्य पुण्यं वदाम्यहम्। कुरुक्षेत्रादिनिखिलपुण्यतीर्थस्वनेकषः आत्मतुल्यधनं सूर्यग्रहणे सर्वतोमुखे। विप्रेभ्यो व्यासमुखेभ्यो दत्त्वा यत्फलमश्नुते तत्फलं सम्भवेत् तस्य सत्यं सत्यं न संशयः। एतच्छिवपुराणं हि गायते यो अप्यहर्निशम् आज्ञां तस्य प्रतीक्षेरन देवा इन्द्रपुरोगमाः। एतच्छिवपुराणं यः पठन् शृण्वन् हि नित्यशः यद्यत् करोति सत्कर्म तत्कोटिगुणितं भवेत्। समाहितः पठेद्यस्तु तत्र श्रीरुद्रसंहितां स ब्रह्मज्ञो अपि पूतात्मा त्रिभिरेव दिनैर्भवेत्। तां रुद्रसंहितां यस्तु भैरव प्रतिमान्तिके त्रिः पठेत् प्रत्यहं मौनी स कामान् खिलान् लभेत्। तां रुद्रसंहितां यस्तु सम्पठेत् बटबिल्वयोः प्रदक्षिणां प्रकुर्वाणो ब्रह्महत्या निवर्तते। कैलाससंहिता तत्र ततोऽपि परमास्मता ब्रह्मस्वरूपिणी साक्षात् प्रणवार्थप्रकाशिका। कैलाससंहितायास्तु माहात्म्यं वेत्ति शङ्करः। कृतस्नं तदर्थं व्यासश्च तदर्थं वेदम्यहं द्विजा। तत्र किञ्चित् प्रवक्ष्यामि कृतस्नं वक्तुं न शक्यते। यज्ज्ञात्वा तत्क्षणाल्लोकश्चित्तशुद्धिमवाप्नुयात्। न नाशयति यत्पापं सरौद्रीसंहिता द्विजा। तन्न पश्याम्यहं लोके मार्गमाणोऽपि सर्वदा। शिवेनोपनिषत्सिन्धुमन्थनोत्पादितां मुदा कुमारायार्पितां तां वै सुधां पीत्वा मरो भवेत्। ब्रह्महत्यादिपापानां निष्कृतिं कर्तुमुद्यतः
मासमात्रं संहितां तां पठित्वा मुच्यते तथा। दुष्प्रतिग्रह दुर्भोज्य दुरालापादिसंभवम् पापं शक्रतकीर्तनेन संहिता सा विनाशयेत्। शिवालये बिल्ववने संहितां तां पठेत् तु यः स यत्फलमवाप्नोति तद्वाचोऽपि न गोचरे। संहितां तां पठन् भक्त्या यः श्राद्धे भोजयेत् द्विजान् तस्य ये पितरः सर्वे यान्ति शम्भो परं पदम्। चतुर्दश्यां निराहारो यः पठेत् संहितां च तां बिल्वमूले शिवः साक्षात् सदैवैश्च प्रपूज्यते। अप्यन्नाः संहितास्तत्र सर्वकामफलप्रदाः उभे विशिष्टे विज्ञेये लीलाविज्ञानपूरिते। तदिदं शैवमाख्यातं पुराणं वेदसंहितं निर्मितं तच्छिवेनैव प्रथमं ब्रह्म संहितं। विदेशं च तथा रौद्रं वैनायकमथौमिकं मात्रं रुद्रैकादशकं कैलासं शतरुद्रकं कोटिरुद्रसहस्राद्यं कोटिरुद्रं तथैव च वायवीयं धर्मसंज्ञं पुराणमिति भेदतः। संहिता द्वादशमिता महापुण्यतरा मताः तासां संख्यां बुब्रुवे विप्राः शृणुतादर तो अखिलं। विदेशं दशसहस्रं रुद्रं वैनायकं तथा ओमं मात्रपुराणाख्यं प्रत्येकाष्टसहस्रकं त्रयोदशसहस्रं हि रुद्रैकादशकं द्विजाः। षट्सहस्रं च कैलासं शतरुद्रं तदर्धकं कोटिरुद्रं त्रिगुणितमेकादशसहस्रकं सहस्रकोटिरुद्राख्यमुदितं ग्रन्थसंख्यया। वायवीयं ख्यातिशतं धर्मं रविसहस्रकं तदेव लक्षसंख्याकं शैवं संख्याविभेदतः। व्यासेन तत्तु संक्षिप्तं चतुर्विंशत्सहस्रकं शैवं तत्र चतुर्थं वै पुराणं सप्तसंहितं। शिवेन कल्पितं पूर्वं पुराणं ग्रन्थसंख्यया शतकोटिप्रमाणं हि पुरा सृष्टौ सुविस्तृतं। व्यस्ते अष्टादशधा चैव पुराणे द्वापरादिषु चतुर्लक्षेण संक्षिप्ते कृते द्वैपायनादिभिः प्रोक्तं शिवपुराणं हि चतुर्विंशत्सहस्रकं श्लोकानां संख्यया सप्तसहितं ब्रह्म संहितं। विद्वेश्वराख्या तत्राद्या रौद्रीकेया द्वितीयिका तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका पंचमी चैव मौम्याख्या षष्ठी कैलाससंज्ञिका सप्तमी वायवीयाख्या सप्तैवं सहिता मता। सप्तसहितं दिव्यं पुराणं शिवसंज्ञकं वरीवर्ति ब्रह्मतुल्यं सर्वोपरि परिगतिप्रदम्। एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते। श्रुतिस्मृतिपुराणेतिहासागमशतानि च एतच्छिवपुराणस्य नार्हन्त्यलपां कलामपि। शैवं पुराणममलं शिवकीर्तितं तद् व्यासेन शैवप्रवरेण
च संगृहीतं संक्षेपतः सकलजीवगुणोपकारं तापत्रघ्न मतुलं शिवदं शतां हि विकैतवो धर्म इह प्रगीतो वेदान्तविज्ञानमयः प्रधानः अमत्सरान्तर्बुधवेद्यवस्तु सत्क्लृप्त मंत्रौध त्रिवर्गयुक्तं शैवपुराणतिलकं खलु सत्पुराणं वेदविलसत्परवस्तुगीतं यो वै पठेच्च शृणुयात् परमादरेण शम्भुप्रियः स हि लभेत परमां गतिं वै। इति श्रीमहापुराणे प्रथमायां विद्वेषसंहितायां मुनिप्रश्नोत्तरवर्णनं नाम द्वितीयोऽध्यायः।